ओम. संस्कृत मुद्गल पुराण खंड 9 योगचरितम अध्याय 15 चित्तभूमी निरोधेन गणेश रहस्य योगम. श्री गणेशाय नमः. मुद्गल उवाच. अथो लयं प्रवक्ष्यामि येन चित्तं लयं व्रजेत् ब्रह्मण्यास्थाय योगं च ज्ञात्वा योगं प्रजापते. लयश्चतुर्विधः प्रोक्तो नित्यो नैमित्तिकः परः. तृतीयः प्राकृतो विप्रैः सारस्वतश्चतुर्थकः. कर्माकर्मविकर्माख्यो नित्यः प्रोक्तो बुधैः पुरा. कर्मानुकूलभावेन जनानां जननादिकं क्षणक्रमादिमारभ्य युषामतः समास्थितः. गर्भाधानाद्यवस्थानां प्रकाशस्य प्रकथ्यते. ब्रह्मणो दिवसान्तेश्च कुण्ठितो नात्र संशयः. नैमित्तिकलयेनैव त्रिलोकलयाकारिणा शुभाशुभयुतः सर्वे जन्तवो लयमाययुः. शुभाशुभफलैर्हीना बभूवुः कर्मकुण्ठनात्. स्वर्गमण्डलपर्यन्तं त्रैलोक्यं प्रलयं गतं. तावता सप्रमाणेन नित्यः संकथितो बुधैः. अथो नैमित्तिकं दक्ष कथयामि समासतः. चतुर्गुणसहस्राणि ब्रह्मणो दिनमुच्यते. नैमित्तिको दीनान्तो यस्तदायं वर्तते लयः. तेन नैमित्तिकः प्रोक्तो नाम्ना सर्वार्थको विदैः. अधुना प्राकृतं वच्मि त्रव्यस्थाभिर्युतं लयं. महाकारणगं चेदं स प्राकृत उदाहृतः. तत्त्वानामेकभावेयं स्थूलसूक्ष्मसमात्ममान्. प्राकृतः प्रकृतिस्त्वात् कथ्यते विबुधैः परः. सारस्वतं परं पूर्णं शृणु योगप्रदं प्रभो. निरोधचित्तभावेन पञ्चचित्तलयात्मकं. मनोवाणीमयं सर्वं विश्वं नानास्वभावगं. मनोवाणीविहीनं स्वप्रज्ञातं विदुर्बुधाः. वाण्या संकथ्यते भावो मनस्तत्र प्रगच्छति. नानापदार्थभिन्नत्वात् सर्वेषां प्राणिनां प्रभो. वाण्या वाणीविहीनं यत् कथितं ब्रह्म हृद्गतं. चित्तं समाधिना तत्र सदा तिष्ठन्ति तादृशं. वाणी सा द्विविधा प्रोक्ता ब्रह्माकारा जगन्मयी. तयोर्नाशे लयः प्रोक्तः परः सारस्वतो बुधैः. सरस्वतीलयं यत्र योगभावात् प्रगच्छति. महावाक्यादिसंयुक्ता स सारस्वत उच्यते. सारस्वतलयेनैव चित्तं पञ्चविधं प्रभो. चिन्तामणौ लयं कृत्वा तिष्ठत्वं योगिसम्मतः. एतत् सर्वं समाख्यातं योगदं ते समासतः. गोपयन् महायोगं ततो योगी भविष्यसि. महायोगं कथयस्व त्वमिमं कस्मै प्रजापते. पात्रहीन प्रभावेण
भ्रंशदस्ते भविष्यति वासनाहीन भावेन गणेशज्ञानलालसान् तान् बोधय विशेषेण तदायं शुभदो भवेत्। अत्र ते कारणं दक्ष कथयामि समासतः। तत्र श्रवणमात्रेण संशयस्तु लयं व्रजेत्। योगाकारो गणेशानो यदाखिलपरोद्भवत् तदा तं वचनं माये सिद्धिबुद्धि उचतुः यदि खेलं करोषि त्वमावाभ्यां गणनायक आवां त्वां छादयिष्यावो नानाभावप्रदर्शनात् वेदादिभिस्तत्र वाणीमयी गाथा गजानन स्वरूपं ते यथार्थक्यं कथयिष्यामि मानवान् तेन त्वां ब्राह्मणां नाथ ज्ञास्यन्ते मानवादयः। स्वदुपासनमात्रेण भवेर्यु ब्रह्मभूतकाः न त्वां छादयितुं शक्ते वाणीस्थं गणनायक अतस्तदर्थमानन्दात् कुरु किञ्चित् गजानन। एवं तयोर्वचः श्रुत्वा ते जगात् गजाननः मा खेदं कुरु तं देव्यौ वाणी सम्मोहयाम्यहं मोहिता सा मया वाणी वर्णनं भ्रान्तिदं च मे करिष्यामि ब्रह्मगूढार्थयुतं सत्यार्थभाषितं गूढार्थनैव देवेशा योगशास्त्रतत्त्वदर्शिनः ज्ञास्यन्ति तेन मां सर्वे न भजिष्यन्ति भावतः। सिद्धिबुद्धियुतं ब्रह्म वाणी प्रकटयिष्यति न गणेशमयीं गाथां कथयिष्यति योगदां सिद्धिबुद्धिमयं सर्वं जगद्ब्रह्म प्रसेव्यः यदा शुद्धो नरो भावी तदा मां ज्ञास्याति प्रिये। परं सिद्धियुतं ब्रह्म कथितं सिद्धिदायकं स एव गणनाथोऽयं पतिः सिद्धे प्रमाणतः। परं बुद्धियुतं ब्रह्म परं बुद्धेः प्रकथ्यते गणेश एव सम्प्रोक्तः पतिर्बुद्धेः प्रमाणतः। एवं त्रैविध्यगं वाणी वदिष्यति सदा तु मां सिद्धिदं बुद्धिगं ब्रह्म शास्त्रेष्वेतत्त्रयं मतम्। एवमुक्त्वा गणेशानः पुनस्तूष्णीं बभूवतम् उवाच प्रणनामादौ भक्तिः परमदुःखिता। भक्तिरुवाच वरो दत्तस्त्वया नाथ सिद्ध्यैर्बुद्ध्यै गजानन तेन भक्तविहीनाश्च भविष्यन्ति सदा नरा। अतोऽहं दुःखसंयुक्ता चरिष्यामि निरन्तरं मां पालय गणाध्यक्ष भक्तियुक्तान् जनान् रु। एवमुक्तो गणाध्यक्ष
स्वामुवाच सुदुःखितां भक्तिं भक्तिप्रियः पूर्णः स्मयमानः प्रजापते। श्रीगणेश उवाच मा शोकं कुरु कल्याणी नरा मद्भक्तिकारकाः देवनागासुराद्याश्च भविष्यन्ति न संशयः नानादेव पराये तु भक्त्या जन्मनि संतुष्टा अमरास्तेभ्यो दास्यन्त्यग्निरुचिं मुदा ततस्तेऽग्निं समाराध्य भक्तियुक्ता निरन्तरं तुष्टं तं वै करिष्यन्ति नानायज्ञपरायणाः ततस्तस्य कृपायोगात् देवी भक्तियुताः रहा भविष्यन्ति च ते सर्वे तां भजिष्यन्ति संयताः एवं बहो गते काले संतुष्टा सा प्रदास्यति तेभ्यः सौरीं महाभक्तिं भजिष्यन्ति तया रविं ततो बहो गते काले सूर्यस्तोष समन्वितः उग्रां दास्यति भक्तिं तु वैष्णवीं वैष्णवी तेभ्य आदरात् तया युक्ता भजिष्यन्ति विष्णुं भावसमन्विताः नरास्ततः स सन्तुष्टो बहुकाले भविष्यति तुष्टो विष्णु स्वयं तेभ्यो दाता स्वाद्भक्तिमुत्तमां शैवीं तया ततस्ते तं भजिष्यन्ति सदाशिवं ततो बहो गते काले तुष्टः शम्भुः प्रदास्यति। भक्तिं गाणेश्वरीं तेभ्यो भजिष्यन्ति तया च मां नरः शान्तिसमालभ्य मत्तो योगपरायणाः ब्रह्मभूता भविष्यन्ति भजिष्यन्ति तथापि ते एवं क्रमेण मद्भक्ता भविष्यन्ति नरादयः तद्युक्ता मां भजिष्यन्ति तेषां वश्यो भवाम्यहं न भक्ते ते समं मे वै प्रियं किञ्चित् भविष्यति तद्यत्र यत्र भक्तिर्गता यत्र यथा स्वास्यामि किङ्करः स्वानन्दं लभलाभौ च सिद्धिं बुद्धिं मदीयकं सर्वं तेभ्यः प्रदास्यामि भक्तेभ्यो नात्र संशयः अयं मदीयदेहश्च भक्त्यधनो भविष्यति भक्ताग्रे भक्तरूपेण सदा स्थास्यामि दासवत् कर्मभ्यश्चाधिकं भक्ते तपः परमदुश्चरं तपोभ्यश्चाधिकं ज्ञानं निस्सङ्गपददायकं ज्ञानायोगः समाख्यातो अधिकः शान्तिप्रदायकः तस्माच्च त्वं महाभक्ते भविष्यस्यधिका प्रिया।
भक्ते परं न किंचित मे यदिकं शास्त्रसम्मतं भविष्यति महाभागे मा चिंतां कुरु सर्वथा अन्यद्वाणि मदीयं यत् गूढं रूपं वदिष्यति तदर्थं ते प्रियं भक्ते करोमि शृणु मे वच। तदर्थे ते प्रियं भक्ते करोमि शृणु मे वचः। मदीयभुजसंस्थोऽयं मुद्गलः सर्वदर्पः स एव ब्राह्मणो भूत्वा चरिष्यति निरन्तरं। कृतं तेन मदीयं वै पुराणं वेदबृंहितं गूढार्थ ज्ञोततं भावि सर्वेभ्यो भक्तिदायकं। स्वल्पं तत्र मे भक्ते प्रकटं पश्यतां नृणां शृण्वतां तत्तदा पूर्णं भविष्यति न संशयः। तथापि दुर्लभा भक्तिर्मदीया त्वं भविष्यसि। अतोऽल्पज्ञा न मां देवी भजिष्यन्ति कदाचन। विघ्नं मोद्गलशास्त्रोऽहं करिष्यामि भ्रमप्रदम्। अश्रद्धं तेन नष्टं तद्भविष्यति कदा कदा। तव भावस्य रक्षार्थं मोद्गलं निर्मितं मया। अतः परं महाभक्ते वद किं ते करोम्यहम्। एवं तस्य वचः श्रुत्वा हर्षिता सा ननां प्रभो। हर्षितां सा ननां तं गणेशं भावगम्भीरा न किंचित् पुनरब्रवीन्। एतत्ते कथितं दक्ष गुह्यं विघ्नेश्वरस्य यत्। अतो गुप्तं प्रकर्षेण शास्त्रं कुरु मदीयकं। त्वं दक्षः सर्वभावेषु दक्षादृशो विद्यते। अतस्तुभ्यं मया सर्वं कथितं शास्त्रमुत्तमम्। हृदिस्थेन गणेशेन प्रेरितोऽहं प्रजापते। तदाज्ञया हृदिस्थं ते कथितं शास्त्रमुत्तमम्। अनेन विविधा दक्ष भजत्वं गणनायकं। तेन स्फीतं समासाद्य गाणपत्यो भविष्यसि। ओम तत्सदिति श्रीमदान्ते पुराणोपनिषदि श्रीमद्मौद्गले महापुराणे नवमे खण्डे योगचरिते मुद्गलदक्षसंवादे युगामृतार्थशास्त्रे चित्तभूमिनिरोधेन गणेशरहस्ययोगो नाम पञ्चदशोऽध्यायः। इति योगगीतासूपनिषत्सु सुगमासु एकादशोऽध्यायः।